हरि ओम् महोदय, श्रूयते वा? प्रणमामि आचार्य। श्रूयते आचार्य, सम्यक् श्रूयते। अस्तु, धन्यवादः। तदाचरणं भवतु। ॐ देवसवितर्पितानि करासुव यद्भद्रं तं न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् रौद्रार्हन्ति जनिर्पुण्यैर्महर्षिभिर्हरतिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्थे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्याये गोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो नमः गुरुभ्यश्च नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य तत्र पञ्चचत्वारिंशः पाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् तत्र आचार्य, पञ्चचत्वारिंशत्? क्षन्तव्य नवदशः पाठः नवदशः पाठः हा, पञ्चचत्वारिंशत् तद् अन्यत्र अन्यथा स्मरणम् आगतं। नवदशः पाठः, 19th लेसन्। धन्यवादः। हा, तत्र विभाषाग्रहः, एकक्षणं स्क्रीन् शेर् करिष्यामि। यते खलु PDF। दृश्यते आचार्य। नमस्कार। भवतेश्च इति काशिका नाम काशिका ग्रन्थे भवतेश्च इति उक्तं। तत्र भवः इति उदाहरणं देवार्थे संसारार्थे, भाव इति उदाहरणं च पदार्थे तत्र साधितम्, अथवा कस्मिंश्चिदपि अर्थे भावशब्दः अपि सिद्ध्यति इति उक्तम्। अच् प्रत्ययपक्षे अण् प्रत्ययपक्षे च क्रमशः, अर्थात् एतद् उपद्वयं सिद्ध्यति। परन्तु इदं वचनं भाष्ये न दृश्यते। भाष्ये तु एतत् प्रकारान्तरेणैव साध्यते इति तत्र उक्तं। भाष्यमते तु प्राप्त्यर्थात् चुरादिण्यन्तात् णच् भवति, भावः इति रूपं सिद्धं भवति इत्युक्तम्। तदनन्तरं गेहे कः इति सूत्रम् अस्माभिः पठितम्। गेहे कर्तरि ग्रहः कः स्यात्, ग्रहधातोः कप् प्रत्ययो भवति इति अस्य अर्थः दृष्टः। ततः गृह्णाति धान्यादिकमिति गृहम्, गृहमिति उदाहरणं साधितम्। तात् स्यात् ताराः अपि गृहाः भवन्ति इति एषा पङ्क्तिः अपि अस्माभिः पठिता। पत्न्यर्थे अपि
गृहशब्दः प्रयुज्यते इति तत्र उक्तम्। एतावान् विषयः गते पाठे विचारितः। अधुना 20 पाठः पूर्वकृदन्तप्रकरणस्य आरब्धः भवति। तत्र अग्रिमं सूत्रं पठनीयम् अस्ति मान्यः। सूत्रं भवति एवं: शिल्पिनि ष्वन् इति। शिल्पिनि इति सप्तमी विभक्तेः एकवचनान्तं भवति। शिल्पिन् इति शब्दस्य सप्तमी एषा। ष्वन् इति तु प्रथमान्तं भवति, प्रथमा विभक्तेः एकवचनान्तम्। ततः उच्यते क्रियाकौशलं शिल्पम्। आम्, अस्तु। सूत्रार्थः कथं लब्धः इति चेत् तदेव धातोः प्रत्ययः परश्च इति अधिकारत्रयमायाति। तत्रापि सूत्रार्थं सम्यक्तया अवगच्छेयुः अध्येतारः इति एतदर्थं किं नाम शिल्पम्। वस्तुतः शिल्पम् अस्य अस्ति अथवा शिल्पम् अस्मिन् अस्ति। तत्र अस्मिन् अर्थे प्रत्ययः भवति। क्षन्तव्यम्, एकक्षणं। समूहे सम्भाषणकक्षाविषये पृच्छति महोदय। सत्रं कदा भविष्यति वदामि अस्मै। सायं 7:00 वा अथवा भवन्तः कदा इच्छन्ति। कक्षा चलति। अस्तु, चिन्ता नास्ति, क्षन्तव्यः। आम्, गच्छामः। शिल्पिनी इति शब्दस्य अत्र उक्तं खलु शिल्पिन् इति मूलशब्दः अस्ति। वस्तुतः अत्र शिल्प इति शब्दात् मतुवर्थे इनि प्रत्ययः भवति। शिल्पम् अस्य अस्ति अथवा शिल्पम् अस्मिन् अस्ति इति। शिल्पी पुल्लिङ्गे, स्त्रीलिङ्गे शिल्पिनी, पुल्लिङ्गे सप्तमी विभक्तेः एकवचने शिल्पिनी इति जायते। अत इनिठनौ इत्यनेन इनि प्रत्ययः भवति शिल्प इति शब्दात्। तत्र नमस्कारः महोदय, तत्र मतु प्रत्यये इति उक्तवान् किल, मतुप् अस्ति वा? मतुबर्थे प्रत्ययः अस्ति। ओ मतुप्, तस्य तस्य अस्मिन् अस्ति इति मतुप् भवति। तस्मात् अनन्तरम् इट्ठ अथ इटनौ इति सूत्रेण भवति। नैव, हा, अत इनिठनौ इत्यनेन सूत्रेण। तस्य अपवादसूत्रम् अस्ति वा मतुप् इत्यस्य सूत्रस्य? आम् आम्, नाम अत इनिठनौ अर्थात् अतः हा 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 अकारात् शब्दात् हा मतुबर्थे। मतुबर्थः तु सः एव कः, तत् अस्य अस्ति तत् अस्मिन् अस्ति इत्येव हा, मतुबर्थो भवति। सत्यम्, अस्तु अस्तु। अतः तत्र इनि प्रत्ययः भवति। इनि एतस्य तु इन् इति अवशिष्यते अवगतं महोदय। इत्यस्ति विषयः। आम्, यथा दण्डः अस्य अस्ति इति दण्डी इतिवत्। सन्न्यस्तपरम्परायाम् अथवा संन्यासपरम्परायां सन्न्यासिनः दण्डिनः भवन्ति। नाम तेषां बहुविधेषु नियमेषु एकः नियमः अयमपि भवति, तैः दण्डधारणं करणीयम्। यथा आदिगुरुः शङ्कराचार्यः अथवा तस्य परम्परायां वर्तमानाः अधुना पीठासीनाः मठाधीशाः दण्डं धारयन्ति, अतः ते दण्डिनः इत्युच्यन्ते। अस्तु,
तद्वदेव शिल्पम् अस्य अस्ति इति शिल्पी। तत्र अग्रे कथयति किं नाम शिल्पम्। कथयति क्रियाकौशलं शिल्पम्। क्रियायां कौशलं यद् भवति तत् शिल्पं भवति। क्रिया नाम किमपि कर्म, तत्र कौशलं विशेषेण तत्र दक्षता, दाक्षिण्यं, अ, तत्र मास्टरी इति वदामः खलु वयम् आङ्ग्ले, सः विषयः तत् शिल्पं भवति। तद्वत् कर्तरि नाम शिल्पं भवति यस्मिन् कर्तरि नाम कश्चन कर्ता कस्याश्चित् क्रिया कौशलः तस्मिन् कर्तरि किञ्चन क्रिया कौशलं भवति, तादृशकर्तृर्थे शुन् प्रत्ययः भवति इति सूत्रस्य अर्थः। शुन् स्यात् अर्थात् शुन् भवति इति सूत्रस्य अर्थः। अधुना क्रियाः तु बह्व्यः सन्ति। यथा अहम् अधुना यां क्रियां कुर्वन् अस्मि सा क्रिया पाठनक्रिया। एवमेव प्रतिमानवं प्रातरुत्थाय सायङ्कालनिद्रां यावत्, रात्रौ निद्रां यावत् बह्व्यः बह्वीः क्रियाः करोति अथवा बह्व्यः क्रियास्तेन क्रियन्ते। तर्हि स यत् नाम यस्यां कस्यामपि कौशलं चेत् ताद्वत् कर्तरि शुन् प्रत्ययो वा इति चेत् तथा न। अत्र काश्चन परिगणिताः एव क्रियाः सन्ति। तद्वत् कर्तरि एव शुन् प्रत्ययः भविष्यति। तर्हि ताः परिगणिताः क्रियाः काः इति चेत् ताः परिगणिताः क्रियाः अग्रिमवार्तिकद्वारा उच्यमानाः वर्तन्ते। यथा नृतिखनिरञ्जिभ्य एव इति। नाम नृतधातोः खन् धातोः रञ्जधातोः एव तत्र एषः शुन् प्रत्ययः भविष्यति, यः शुन् प्रत्ययः शिल्पवति कर्तृर्थे उच्यमानः वर्तते अथवा शिल्प्यर्थे उच्यमानः वर्तते। तर्हि तत्र वयं क्रमशः एतान् धातून् अपि द्रक्ष्यामः। यथा नृति इत्यत्र तत्र नृति गात्रविक्षेपे इति धातुः भवति। खनि खनि अर्थात् खनु अवधारणे इति धातुः भवति। तद्वत् रञ्जि रञ्जि अर्थात् रञ्जरागे इति धातुः भवति। क्रमशः पश्यामः। तर्हि प्रथमतया अत्र रूपं साध्यते नृत धातु नृती गात्र विक्षेपे इति दिवादिस्थः एषः धातुः भवति। नृत्यते नृत्यतः नृत्यन्ति इति तत्र अस्य रूपाणि भवन्ति। नृती इति धातोः ईकारस्य उपदेशे जनुनासिक इति इत्यनेन इति संज्ञा भवति। नृत् इति अवशिष्यते। ततः अत्र शिल्पिनि शुन् इत्यनेन शुन् प्रत्ययो भवति। शुन् इत्येतस्य नकारस्य हलन्त्यम् इत्यनेन इति संज्ञा भवति। षकारस्य च तत्र शिद्गौरादिभ्यश्च इत्यनेन क्षन्तव्य षकारस्य च शः प्रत्ययस्य इत्यनेन इति संज्ञा भवति। अवशिष्यते किं वु इति एतावानेव भागः अवशिष्यते। ततः युवोरनाकौ इत्यनेन वु स्थाने अकादेशः क्रियते। नृत् आकार पुनः लघु पुगन्तलघुपदस्य च इत्यनेन सूत्रेण ऋ इति लघुपदभूतस्य वर्णस्य उरण्डपरः इति परिभाषा साहाय्येन अर् इति गुणः भवति। नर्त अक मेलनेन नर्तक
ततः विभक्तिकार्ये कृते नर्तकः इति रूपं सिद्धं भवति। नृत्यं करोति खलु यः सः नर्तकः भवति। एवमेव स्त्रीलिङ्गपक्षे नर्तकी इति भविष्यति। नर्तक इति एतावान् शब्दः यदा साधितः भवति ततः स्त्रीप्रत्ययप्रकरणे एकं सूत्रं पठ्यते षिद्गौरादिभ्यश्च। तस्य सूत्रस्य अर्थो भवति षिदन्तः यः शब्दः गौरादिगणे पठितश्च यः शब्दः तस्मात् स्त्रीत्वविवक्षायां ङीष् इति प्रत्ययो भवति। ङीषः इ अवशिष्यते। अतः नर्तक इ इत्यवस्थायां ककारोत्तरवर्तिनः अकारस्य यस्येति च इत्यनेन लोपः भवति। नर्तक इ मेलनेन नर्तकी इति रूपम् अपि तत्र सिद्धं भवति। पश्यन्तु, नृत्यम् एकं शिल्पं भवति। भरतनाट्यं करोति वा, कथक नृत्यं करोति वा, अथवा मैकल् जैक्सन् वत् ऊट्पटाङ्ग् नृत्यं करोति वा। ऊट्पटाङ्ग् इति हिन्दी शब्दः अस्ति। नाम सः यद्यपि अस्तु, तस्य सः प्रकारः आसीत्, सः विश्वप्रसिद्धः जातः। परन्तु अस्माकं भारते तु प्राधान्येन धाराद्वयं, शास्त्रीयं कथकनृत्यं, भरतनाट्यनृत्यम् इति। सः तत् एकं शिल्पम् अस्ति, नाम क्रियाकौशलम् अस्ति तत्। एवं यः कोऽपि नर्तकः भवितुं न अर्हति, या कापि नर्तकी भवितुं न अर्हति, तत्र श्रमः तत्रापि अपेक्षितः भवति। यद्यपि यः कोऽपि नर्तकः भवितुम् अर्हति, परन्तु तं कोऽपि न पश्यति। कुतः? यतः सः न जानाति। कथञ्चित् विवाहादिषु अथवा अन्यत्र कथञ्चित् नृत्यं करोति, परन्तु वस्तुतः क्रियाकौशलं नृत्यस्य यस्मिन् भवति सः नर्तकः भवति, सा च नर्तकी भवति। नृति गात्रविक्षेपे, गात्रस्य विक्षेपः नाम तदेव नृत्यवेलायाम् अस्माकं गात्रं नाम शरीरं यद् वर्तते तस्य विक्षेपः नाम विविधैः भङ्गिम्निः, विविधैः भङ्गिम् हा, विविधैः भङ्गिमभिः, भङ्गिमन् शब्दः नकारान्तः पुल्लिङ्गे, विविधैः शरीरभङ्गिमभिः शरीरस्य विविधैः च क्रियाकलापविशेषैः तत्र नृत्यक्रिया सम्भवति। अतः तादृशं कौशलं नर्तकस्य, नर्तक्याः वासविधे भवति। अतः तादृशे अर्थे अत्र शृण् प्रत्ययः विहितः भवति इत्यर्थः। इति एकम् उदाहरणं। रूपसिद्धिसहितम् एतत् प्रथमम् उदाहरणम् अवगतं खलु मान्यः? महोदय, एकः प्रश्नः अस्ति, श्रूयते वा आम्, भवद्भिः? श्रूयते श्रूयते, वदन्तु। शिल्पम् अस्मिन् अस्ति, शिल्पी इति भवति वा? आमाम्। शिल्पिः इति पुल्लिङ्गशब्दः किल, न तु स्त्रीलिङ्गशब्दः वा? न न, शिल्पी शिल्पि शिल्पी शिल्पम् अस्य अस्ति इत्यस्मिन् अर्थे शिल्पधातोः अत इनिठनो इत्यनेन इनि प्रत्ययः भवति, तस्य इन् अवशिष्यते। अस्तु। शिल्प इन् यस्येति चैत्यनेन पकारोत्तरवर्तिनः अकारस्य लोपः। शिल्पु इन् शिल्पिन्। हा अस्य नकारान्तस्य रूपाणि पुल्लिङ्गे शिल्पी, शिल्पिनौ, शिल्पिनः। हा, शिल्पी इति पुल्लिङ्गशब्दः। एवं। अस्तु। न न, परन्तु शब्दस्तु एषः त्रिलिङ्गी अपि भवितुमर्हति, विशेष्यनिघ्नः एषः शब्दः। यदि यस्मिन् शिल्पम् अस्ति सः यदि पुमान् तर्हि शिल्पी, काचिद् यदि अस्ति तर्हि शिल्पिनी, नपुंसकम् अस्ति चेत् शिल्पि, तत्र ह्रस्व इकारः भविष्यति। पुल्लिङ्गे तु शिल्पी इति प्रथमाविभक्तेः एकवचनं। परन्तु शिल्पी इति तु यः शिल्पं करोति इति नास्ति वा? नास्ति नास्ति, शिल्पं यस्मिन् अस्ति। शिल्पं यस्मिन् अस्ति। इदानीं ओ एवं। यथा अयोध्यायां
श्रीरामचन्द्रस्य विग्रहः निर्मितवान् कर्णाटकदेशीयः कश्चन शिल्पी। तर्हि सः मूर्तिनिर्माणसमये, विग्रहनिर्माणसमये शिल्पं न करोति, परन्तु केनचन विशिष्टेन शिल्पेन मूर्तिं करोति अथवा विग्रहं करोति, विग्रहं निर्माति। शिल्पं तु तस्मिन् अस्ति, अन्तः अस्ति, क्रियाकौशलं तु तस्मिन् अस्ति। तत् क्रियाकौशलमाध्यमेन सः विग्रहादिनिर्माणं करोति। एवं नृत्यकौशलं तस्मिन् अस्ति, नृत्यकौशलमाध्यमेन सः नृत्यं करोति। नाम शिल्पं करोति इति शिल्पी इति न, शिल्पम् अस्मिन् अस्ति, शिल्पम् अस्याम् अस्ति वा, शिल्पिन् अस्मिन् अस्ति अथवा अस्य अस्ति इति वा अर्थे शिल्पी इति शब्दः साधनीयः। तर्हि यः इत्युक्ते शिल्पी इत्युक्ते एक्स्पर्ट्। हाँ, वक्तुं शक्यते। न, परन्तु यः शिल्पं करोति सः किं वदामः, सः कः भवति तर्हि? अ, शिल्पी अपि हाँ, शब्दः अस्ति तथापि न? तादृशी अपि विवक्षा भवितुम् अर्हति। यथा उदाहरणाय हा हा। हम्म, कश्चन मम सविधे आगतवान् पठनाय, भोः विग्रहं मया निर्मातव्यम् अथवा मया नृत्यं पठनीयं। कस्यचित् नृत्यगुरोः सविधे कश्चन वा काचित् वा आगतवती, मया नृत्यं पठनीयम्। सः किमपि न जानाति, क ख एबीसी अपि न जानाति नृत्यस्य। तर्हि तस्मिन् तादृशस्य शिल्पस्य निर्माणं करोति कश्चन गुरुः, आचार्यः। तादृशसन्दर्भे तु तत्र शिल्पं करोति इति शिल्पकारः इति कुम्भकारवत् शिल्प उपपदे सति कृधातोः कर्मण्यनित्यनेन अणप्रत्ययः वक्तव्यः। तत्र शिल्पकारः इति वक्तव्यं यत्र कश्चन शिल्पं कुर्वन्नस्ति कस्मिंश्चित्। सम्यक्। यदा तु कश्चन शिल्पं प्राप्य तेन शिल्पेन किमपि अन्यत् साधयन्नस्ति, तदा तु सः शिल्पी एव। यथा नर्तकः, तस्मिन् शिल्पम् अस्ति, नृत्यक्रियाकौशलम् अस्ति तस्मिन्, अतः सः सम्यक् नृत्यं करोति। तर्हि शिल्पक्रियाकौशलं यदा अन्तः आगतं तदा सः पुनः नृत्यक्रियाकौशलं न करोति, नृत्यक्रियां करोति। नृत्यक्रियाकौशलम् एकः भिन्नः विषयः, नृत्यक्रिया इति भिन्नः विषयः भवति। अतः यथा भवत्या विवक्षितं तत्र शिल्पकारः इति वक्तव्यं, नाम शिल्पं करोति एषः कस्मिंश्चित्, परन्तु यदा सः शिल्पस्य विनियोगं करोति तदा तु सः वस्तुतः शिल्पी इति अस्ति। परन्तु कल्पद्रुमायामपि एवमेव शिल्पं करोति शिल्पी इति उक्तं महोदय, इत्येव क्लेशः आसीत्। कल्पद्रुमेव एकक्षणं हा, पश्यामि। पश्यतु महोदय, कल्पद्रुम शब्दकल्प, हा शब्दकल्पद्रुम शिल्पं क्रियाकौशलम् अस्ति न, कुत्र तत्र दत्तं? मोनियर् विलियम्स् मध्ये दत्तं शिल्पं करोति। पश्यन्तु, कल्पद्रुमं पश्यन्तु, शिल्पं क्रियाकौशलम् अस्य अस्ति इति इनि शिल्पकारः। क्रियाकौशलम् अस्ति इत्युक्ते क्रिया कर्तुं कौशलम् अस्ति यस्मिन् सः शिल्पी इति अपि वक्तुं शक्नुमः आम्, खलु। आम्। अतः तत्र शिल्पी इत्युक्ते एकस्मिन् अर्थे यः शिल्पं करोति इति वक्तुं शक्नुमः, नो चेत् शिल्पस्य कौशलं यस्मिन् अस्ति तदपि भवति इति चिन्तयामि। तद् शिल्पं करोति इति अर्थे यदि इनि प्रत्ययः वक्तव्यः, हा, तर्हि तत्र
इनि प्रत्ययः करोति इत्यर्थः केन? शिल्पकर्ता इति उक्तं किल, पश्यतु तत्र शिल्पी इत्युक्ते शिल्पकर्ता अपि उक्तं कल्पद्रुमायाम्। हम्म। अतः एव तत्र तु सामान्यतया समासेन सः अर्थः उक्तः नाम शिल्पस्य कर्ता शिल्पकर्ता। सत्यं। वस्तुतः व्याकरणगतः अर्थः कः उक्तः, सः सः अर्थः अभिप्रायतः उक्तः शिल्पकर्ता इति। व्याकरणगतः व्युत्पत्त्या लब्धः अर्थः कः, सः मुख्यतया पूर्वमुक्तः कल्पद्रुमे शिल्पम् अस्य अस्ति अथवा शिल्पम् अस्मिन् अस्ति। अस्तु। अतः अभिप्रायपरतया शिल्पकर्ता इति अर्थः तत्र उक्तः स्यात्। अस्तु। क्लेशः नास्ति तादृशे अर्थे स्वीकारे अपि क्लेशः नास्ति, परन्तु शिल्पस्य कर्ता इति अर्थः शिल्पी इति शब्दस्य अ, तत्र अभिप्रायतः वक्तव्यः। यद्यपि शिल्पस्य कर्ता इति यदि शिल्पी इति साक्षात् वदामः तर्हि शिल्पं करोति इति अर्थे शिल्पशब्दात् इनि प्रत्ययः केन सूत्रेण करोति इति अर्थे सः प्रश्नः तत्र जायते। तादृशप्रश्ने जाते करोति इत्यर्थे इनि प्रत्ययः विहितः अस्ति इति अहं न स्मरामि। अतः पश्चात् अभिप्रायतः वक्तुं शक्नोमि शिल्पकर्ता। शिल्पकर्ता इति तर्हि तदेव वस्तुतः लाक्षणिकः प्रयोगः भवति। यथा अ, नृत्यं करोति तर्हि नृत्यं। हा। नृत्याख्यं शिल्पं करोति सत्यम्। इति स्यात् इति चिन्तयामि। अस्तु महोदय। अग्रे द्वितीयः धातुः परिगणितः खनु। अवधारणे नाम खननं कर्तुम् एषः धातुः भवति। तर्हि तत्र तदेव नाम यः खननं करोति, खननमपि एकं कौशलम्। अतः अत्रापि खनकः खनकी शुन् प्रत्ययः खन् धातोः भवति तद्वत् पूर्वदेव उ एतस्य स्थाने तत्र अकादेशः भवति खन आका खानाका ततः सुप्रत्ययः ऋतुविसर्गादिकं कृत्वा खानाकाः इति सिद्धं भवति। आम् अत्र अत्रापि षिद्गौरादिभ्यश्च इत्यनेन स्त्रीत्वपक्षे ङीष् भवति खनकी इति भवति। कृषिक्षेत्रे खननं क्रियते खलु खनित्रेण लुनात्रेण अथवा गृहनिर्माणादौ गृहस्य आधारनिर्माणसन्दर्भे अपि खननं क्रियते खलु। अद्यत्वे तु यान्त्रिकं सर्वं जायमानं जातं च वर्तते। अतः जेसीबी यन्त्रम् आगच्छति स्वकीयनेकेन बृहद्दन्तेन सर्वत्र खननं करोति। यद्यपि यन्त्रं न करोति तत्रापि उपविष्टः कश्चन चालकः एव करोति। अतः एतदपि क्रियाकौशलम् इति। अस्तु मन्ये द्वितीयम् इदम् उदाहरणमपि भवतां स्पष्टं स्यात्। तृतीयः धातुः अत्र पठितः रञ्ज इति। रञ्ज रागे रागार्थकः सः धातुः भवति इत्युक्तं खलु। आ अस्मिन् विषये एकं वार्तिकम् इतोपि पठनीयं, परन्तु ततः पूर्वं भवन्तः रञ्जधातोः शिल्पिनी शुन् इत्यनेन सूत्रेण नितिखने रञ्जिभ्य एव इति वार्तिकसाहाय्येन च तत्र शुन् इति प्रत्ययं कर्तुं प्रभवन्ति। स्थितिः जायते रञ्ज वु रञ्ज वु इति अवस्थायाम् अकादेशं कुर्वन्तु रञ्ज आका। रञ्ज इत्यत्र वस्तुतः ञ इति यः श्रूयते खलु अत्र पश्यन्तु र ञ ज रञ्ज सः ञ वस्तुतः नकारात् लब्धः अथवा नकारः नकारोपधः भवति एषः धातुः।
रनज तर्हि अत्र यः नकारः भवति तस्य नकारस्य लोपार्थं नाम अस्य नकारस्यैव अनुस्वारः जातः भवति केन नश्चापदान्तस्य झल् इत्यनेन ययि पर अनुस्वारस्य ययि परसवर्णः इत्यनेन परसवर्णत्वेन ञकारः लब्धः भवति अस्य नकारस्य लोपार्थमपि एकं वार्तिकं पठ्यते किं तत् असि अक्कि अनेचरञ्जेर्नलोपो वाच्यः इति अस्ति अर्थात् असि एते सर्वे प्रत्ययाः वर्तन्ते अस् इति प्रत्यय सप्तमी अस्ति असि अकि अने एते सर्वेपि एतानि सर्वाणि सप्तम्यन्तानि पदानि सन्ति असि अर्थात् अस् इति प्रत्ययः यदा परे भवति तदा आका इति प्रत्ययः यदा परे भवति तदा एषः तु अधुना अस्माकं कृते लब्धः अपि अस्ति आक इति आन इति च प्रत्ययः परे भवति यदा तदा रञ्जेर्नलोपो वाच्यः रञ्ज धातोः नकारस्य लोपः भवति इति अतः रञ्ज अक इति अवस्थायां नकारस्य लोपे सति रज अक रजक इति रूपं सिद्धं भवति पक्षे रजकी स्त्रीत्वविवक्षायां रजकशब्दात् शुण् प्रत्ययो भवति शुनः उ एतस्य स्थाने अकादेशे सति रजकी इति च रूपं तत्र सिद्धं भवति इति अस्ति अत्रत्यः विशेषः स्पष्टम् उदाहरणानि स्पष्टानि तर्हि अत्र अग्रे सिद्धान्तचर्चा काचित् करणीया अस्ति अग्रे पठामः मान्यः आम् आं महोदय दूरवाण्यामस्मि क्षम्यताम् अस्तु अग्रे उच्यते भाष्यमते तु नृतिखनिभ्यामेव शुन् इति अस्ति नाम तत्र भाष्यकारस्तु नृतिखनि इति आभ्यां धातुभ्यामेव शुन् प्रत्ययः उक्तः वर्तते तर्हि रञ्जी एतस्य ग्रहणं केन कृतं प्रायः काशिकाकारेण कृतं वा पश्यन्तु शिल्पिनेषु वार्तिकमिति नर्तकीति षत्वात् इति अस्ति महोदय क्षन्तव्यं तत्र पूर्वस्मिन् वार्तिके असि अके अनेचार् रञ्जेर् लोपो वाच्यम् इत्यनेन तत्र नकारस्य लोपः भवति परन्तु सामान्यरीत्या अपि नकारस्य लोपः भवति किल केन पूर्वस्मिन् सूत्रे न पूर्वस्मिन् तु खनकः इत्यस्मिन् नकारस्य लोपः तु शुन् प्रत्ययस्य हलन्ते मित्रे नकारस्य लोपः भवति किल प्रत्ययस्य न उच्यते खलु रञ्जधातोः उच्यते एतेन ओ वार्तिके रञ्ज् धातुः अस्तु अस्तु ओ रजकः इति भवति अस्तु अस्तु ओ एवं वा अस्तु क्षम्यतां सम्यक् न श्रुतवती तत्र केनापि दूरवाणी कृतम् अस्तु महोदय अस्तु महोदय कृपया तर्हि भाष्यमते तु नृतिखनिभ्यामेव शुन् अर्थात् भाष्य तु वस्तुतः रञ्जधातोः शुन् इति नोक्तः वर्तते तत्र तु नृत् खन् इति आभ्यां धातुभ्यामेव शुन् इति उक्तः वर्तते तथा चेत् एतद् वार्तिकं दीक्षितः कुतः लिखितवान् किं काशिकाकारस्य अनुकरणं कृतवान् अस्ति वा एकवारं काशिकां पश्यामः
आम् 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 सत्यम्। काशिकायाम् अस्ति अत्र नृतिखनि रञ्जिभ्य एव। तथा तथा। अतः काशिकाकारस्य एव अधुना अत्र समालोचनं क्रियमाणमस्ति। भवतु। नाम भाष्यमते नृतिखनिभ्यामेव शुन् इति उक्तः वर्तते। रञ्जधातोः शुन् न उक्तः वर्तते। तर्हि रञ्जधातोः शुन् यदि नोक्तः वर्तते तर्हि कथं रजकः रजकी एतद्रूपद्वयं सिद्ध्येत् इति जिज्ञासायां तत्र कथयति। रञ्जेष् रञ्जेस्तु तत्र कथयति कुन् शिल्पिसंज्ञयोः इति कुन् अग्रे पश्य ओणादिसूत्रमस्ति कुन् शिल्पिसंज्ञयोः इति। नाम रञ्जधातोः तु कुन् इति प्रत्ययः वक्तव्यः। भाष्यकारे रञ्जधातुः कुन् नोक्तः वर्तते तत्तु काशिकाकारेण योजितम् अस्ति इति कथयति। पुनः वु अवशिष्यते। नकारस्य इति संज्ञा ककारस्य इति संज्ञा लोपः च भवति वु इति आयाति। तर्हि तत्र रञ्ज वु इति स्थिते अन्या प्रक्रिया पूर्वदेव भवति। तदेव असि अकि अनेच रञ्जेर्लोपो वाच्यः नकारस्य लोपे सति रजकः इति रूपं सिद्धं भवति। तथा चेत् स्त्रीलिङ्गे अधुना नाम यदा कुन् प्रत्ययः कृतः तदा स्त्रीलिङ्गे रजकी इति रूपं न स्यात्। स्त्रीलिङ्गे तु तर्हि तत्र किमर्थं न भवति महोदय? तदेव तदेव इदानीं षित् प्रत्ययः नास्ति खलु। ओ षिदन्तप्रत्ययः शुन् चेत् षिदन्तप्रत्ययः भवति। अस्तु षिदन्तलक्षणः ङीष् प्रवर्तते तत्र षिद्गौरादिभ्यश्च इत्यनेन। अतः अधुना सत्यम्। ओ षिद् इति नास्ति तर्हि कथं रजकी इति स्यात्। अत एव कथयति रजिका इति भवति। अतः रजक इति शब्दात् टाप् प्रत्ययः भवति। टापः आ अवशिष्यते। रजक आ इति अवस्थायां प्रत्ययस्थात् कात् पूर्वः स्यात् इदाप्यसुपः इति एकं सूत्रम् अस्ति। तेन सूत्रेण जकारोत्तरवर्तिनः अकारस्य इकारादेशो भवति। रजिक आ रजिका इति रूपं तत्र सिद्धं भवति। तत्र अजाद्यटष्टाप् इति न भवति वा टाप् प्रत्यय? अजाद्यतष्टाप् इत्यनेन एव भवति परन्तु अस्तु। टापि परतः इत्त्वं येन भवति तदुक्तं मया। नाम ओ एवं रजिका जकारोत्तरवर्तीयः इत्यस्य अस्तु अस्तु। केन सूत्रेण भवति महोदय तत्र? प्रत्ययस्थात् कात् पूर्वः स्यात् इदाप्यसुपः इत्यनेन। अस्तु अस्तु। अतः रजिका ततः सुप्रत्ययः आयाति। हल्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुप्रत्ययस्य लोपे सति रजिका इति रूपं रमा इति रूपवत् सिद्धं भवति विभक्तिकार्ये कृते। एवं तर्हि रजिका इति तु सिद्धं परन्तु वाङ्मये रजकी इत्यपि खलु रूपं श्रूयते। तत्र शब्दकल्पद्रुमकारः आर्यासप्तशती इत्याख्यस्य ग्रन्थस्य एकं श्लोकम् अथवा अंशम् उदाहृत्य दर्शयति। पारापाट इव रजकीभिर्मलिनो भुक्त्वापि निर्दयन्ताभिः अर्थग्रहणेन विना जघन्य मुक्तोऽसि कुलटाभिः इति तत्र किमपि लिखति। कुतः पठति महोदय? न तदहं दूरवाण्यां पठामि ओ ऐप्। एवं वा?
शब्दकल्पद्रुमे रजकी इति यदि टैप् कुर्वन्ति तदा तत्र शब्दकल्पद्रुमः ओपन् जायते। तत्र सः एकं श्लोकांशं लिखितवान्। परपाठ इव रजकीभिर्मलिनः, तत्र रजकीः इति रजकीभिः इति प्रयोगः कृतः अस्ति। तेन ज्ञायते रजकी इति ईकारान्तः अपि शब्दः अस्ति इति भावः। तर्हि कथं रजकी इति सिद्ध्येत्? अस्माभिः तु काशिकाकारस्य खण्डनं कृतं। शुन् प्रत्ययः अत्र न भवति, अत्र तु उन् प्रत्ययः भवति। अतः भाष्ये तत्र शुन् प्रत्ययस्य प्रसङ्गे रञ्जधातोः परिगणनं न कृतम् अस्ति। अतः अत्र तु कुन् इति प्रत्ययः भवति। ततः च टाप् प्रत्ययं कृत्वा रजिका इति रूपं भवति। रजकी इति तु कथं तर्हि साधनीयं? वाङ्मये तु श्रूयते इति चेत् तत्र अन्यः कश्चन प्रकारः ग्रन्थकारेण उच्यते। अग्रे कथयति पुंयोगे तु रजकी, अर्थात् पुंयोगविवक्षायां तु रजकी इति रूपमपि सिद्धं भवति। अस्य एषः अभिप्रायः अस्ति यत् पुंयोगादाख्यायाम् इत्यनेन सूत्रेण तत्र रजकशब्दात् नी प्रत्ययः भवति, तस्य च ई अवशिष्यते। अतः रजकी इति रूपं पुंयोगविवक्षायामपि सिद्ध्यते। पुंयोगः नाम कस्यचित् स्त्री इति अर्थे अथवा कस्यचित् पत्नी इति अर्थे अपि तत्र रजकशब्दात् प्रत्ययः भवति। किञ्चित् अर्थे भेदः भवति। रजिका इत्यस्य अर्थो भवति या तत्र स्वातन्त्र्येण रजिका अस्ति। वस्त्रं प्रक्षालयति सा नास्ति वा रचिका? तदेव तथापि रजिका रजकी इति अनयोः अर्थयोः भेदः अस्ति। कः अर्थः इति चेत् रजिका सा भवति या स्वावलम्बेन अथवा स्वातन्त्र्येण वस्त्रप्रक्षालनकर्म करोति। नाम सा तस्याः कर्म इदमेव। रजकी तु सा भवति या कस्यचित् रजकस्य पत्नी भवति अथवा स्त्री भवति। सापि वस्त्राणि प्रक्षालयितुं शक्नोति, कदाचित् नापि प्रक्षालयितुं शक्नोति। अतः रजकः अस्ति कश्चन, सः वस्त्रप्रक्षालनकर्म करोति, परन्तु तस्य पत्नी तु गृहे पाकादिकं कार्यं करोति, बालान् पश्यति, गृहं सर्वं सम्यक्तया पश्यति। अतः सापि रजकी भवति। अतः रजकी वस्त्रप्रक्षालनकर्म कुर्यात् इति नास्ति। लोकेऽपि तथा उच्यते। यथा हिन्दीभाषायाः कानिचन उदाहरणानि स्मर्यन्ते। यथा सेठ है कोई, तो उसे हिंदी हिंदी लोक में उसकी पत्नी को सेठानी बोल देते हैं। सेठ अर्थात कोई दुकानदार, बड़ा लाला। और यथा कश्चन पंडितः अस्ति, तो उसकी स्त्री को लोक में बोल देते हैं पंडितायन। सेठ की सेठानी, पंडित का पंडितायन। और ठाकुर की कोई पत्नी है तो उसे ठकुराइन बोल देते हैं। और डॉक्टर की कोई पत्नी तो उसे डॉक्टरानी बोल देते हैं। इति अस्माकमत्र हिन्दीभाषायां सः आचारः अस्ति। यद्यपि कश्चन पंडितः अस्ति तर्हि तस्य पत्नी अपि पंडिता भवेत् इति नास्ति, परन्तु व्यवहारः अस्ति पंडितायन। अरे ये तो पंडितायन है अर्थात पंडित की पत्नी है। ये तो सेठानी है अर्थात सेठ की पत्नी है। सेठ तु तस्य पतिः अस्ति। सेठ तु पत्नी, सेठ नाम तद् आढ्यः कश्चन भवति, सम्यक्तया व्यापारं यः करोति, वैश्यविशेषः।
अतः ये तो सेठानी है। यद्यपि सेठानी या अस्ति सा तत् कर्म न करोति, तस्याः कर्म तु अस्ति गृहे सर्वं व्यवस्थादिकं द्रष्टव्यं। तद्वत् रजकी इत्यपि रजत रजककर्म तु तस्य पतिः करोति, वस्त्रप्रक्षालनं तस्य पतिः करोति। तस्य पत्नी या अस्ति सापि रजकी इत्युच्यते। आम्, पत्युः सहि सहयोगे सा वस्त्रप्रक्षालनं करोति चेत् चिन्ता नास्ति, तदापि सा रजकी एव भवति। परन्तु रजकी इति यदि प्रयोगः कुत्रचित् श्रूयते तर्हि तत्र अयमर्थो भवति यत् तस्य तत्र पुंयोगप्रसङ्गः अस्ति, नाम सा कस्यचित् पुरुषस्य स्त्री अस्ति, सः पुरुषः तद्वाच्यः अस्ति, नाम रजकः अस्ति, तस्य पत्नी रजकी भवति। अत एव गोपस्य पत्नी गोपी इति उदाह्रियते तत्र पुंयोगादाख्यायाम् इत्यत्र। एवं या तु रजिका भवति सा आवश्यकं नास्ति यत् कस्यचित् रजकस्य पत्नी एव स्यात्, न। हम्म। इदानीं पतिः अस्ति कृषकः, सः तु कृषिकार्यं करोति, परन्तु पत्नी वस्त्रप्रक्षालनकर्म करोति, अतः सा रजिका भवितुम् अर्हति, यस्याः तत् कर्मेव तदस्ति। अथवा काचित् विवाहिता नास्ति, ततः पूर्वमेव, नाम कस्यचित् रजकस्य पत्नी नास्ति, कस्यचित् रजकस्य पत्नी नास्ति इति विषयः रजकेण सह विवाहानन्तरमपि शक्यते, विवाहात् पूर्वमपि शक्यते। विवाहानन्तरं कथं शक्यते इत्युक्तमेव, नाम रजकः अन्यत् कार्यं करोति, एषा तु वस्त्रप्रक्षालनकार्यं करोति, अतः एषा रजिका अस्ति। यदि पतिरपि रजकः अस्ति तदा एषा रजकी भवति इति अर्थे भेदः अस्ति। अवगम्यते? तत्र रजकस्य विषये तत्रैव अन्येषु उदाहरणेषु तत् नास्ति। खनकी, नर्तकी इति नास्ति, हा, परन्तु तत्र न भविष्यति, हा यतोहि हा तत्र तु षिदन्तलक्षणः ङीष् प्रवर्तते एव सत्यम्। इति अस्ति। हा, तत्रापि तत्र किं भविष्यति, या तु कस्यचित् खनकस्य पत्नी नास्ति, अथवा कस्यचित् नर्तकस्य पत्नी नास्ति, सापि नर्तकी अथवा खनकी एव भविष्यति। यदि पत्नी अस्ति तदा अपि सा नर्तकी अथवा खनकी एव भविष्यति। कथं तद् वदामि। नर्तकस्य पत्नी इति यदि विवक्षा अस्ति तदा पुंयोगादाख्यायाम् इत्यनेन ङी प्रत्ययं कृत्वा नर्तकी इत्येव रूपं भविष्यति। नर्तकस्य पत्नी नास्ति, तस्याः स्वावलम्बेन इदं कर्म अथवा एतत् कौशलम् अस्ति, पतिः तु वैद्यः अस्ति, एषा नर्तकी अस्ति, तदापि सा नर्तकी एव भविष्यति। यतः षिद्गौरादिभ्यश्च इत्यनेन षिदन्तलक्षणः ङीष् तत्र भविष्यति। तत्र रूपे भेदः नास्ति, स्वरे कदाचित् भेदः स्यात्। यतः ङीप् इति पित् अस्ति, पित्वात् तत्र अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तस्वरः भवति। लेखने भेदः नास्ति, स्वरगतः भेदः तत्र अस्ति, सः तु सूक्ष्मभेदः भवति। परन्तु रञ्जधातोः विषये तथा नास्ति। अत्र तु यस्याः कर्म वस्तुतः वस्त्रप्रक्षालनं, सा रजिका, यस्याः कर्म वस्त्रप्रक्षालनं नास्ति, परन्तु कस्यचन पुरुषस्य रजकस्य पत्न्यादित्वेन तस्याः संयोगः अस्ति, यदि सम्बन्धः अस्ति, यदि, तर्हि सा रजकी भवति इति अत्र अर्थगतः भेदः सूक्ष्मः कश्चन भवति। ज्ञायते? स्पष्टं वा मान्यः? लक्ष्मणं जी स्पष्टम्? आम् आम् आचार्य। अस्तु, अग्रे गच्छामः। अग्रे सूत्रमस्ति गस्थकम् इति।
तत्र गः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। ठकन् इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। आम् अन्ये धातुः कः आचार्य? किमिति प्रथमं तु गः, किमिति मान्यः? द्वितीयम् ठकन् प्रत्ययः। अत्र धातुद्वयमस्ति खलु? अ, नैव नैव, गः इति एकं पदमस्ति, द्वितीयं पदमस्ति थकन्। अखन्, ओ अस्तु। थकन्। अपि च अग्रे अधुना पठामः एव खलु, भवतां किमपि सूत्रप्रतिपादनं तु नास्ति खलु? न आचार्य। अस्तु अस्तु। तर्हि अत्र थकन् इति द्वितीयः प्रत्ययः भवति। क्षन्तव्य, द्वितीयं पदं भवति। गः इति मया उक्तमेव, पञ्चमी विभक्तेः एकवचनान्तं भवति। शिल्पिनि शुन् इत्यतः शिल्पिनि इति अनुवर्तते। ततः धातोः प्रत्ययः परश्च एते अधिकाराः सम्बध्यन्ते। सूत्रस्य अर्थः मूले कृतः अस्ति, पश्यन्तु। गायतेः थकन् स्यात्, अर्थात् गै धातुः भवति। गै शब्दार्थकः धातुः भवति। गै शब्दे तस्मात् धातोः थकन् इति प्रत्ययः भवति। शिल्पिनि कर्तरि, यदा कर्ता कश्चन शिल्पी भवेत् इति। तर्हि तत्र रूपं भवति गाथकः इति। किमपि नास्ति, अत्र गै धातुं स्वीकुर्मः। अत्र यः ऐकारः अस्ति, तस्य ऐकारस्य स्थाने आदेच उपदेशेशिति इत्यनेन सूत्रेण आकारादेशः भवति। गा थकन्, थकन् एतस्य सूत्रेण थकन् प्रत्ययः कृतः। थकन् एतस्य थक इति अवशिष्यते। नकारस्य इति संज्ञा भवति। गा थक इति जायते। ततः सुप्रत्ययः अर्थात् विभक्तिकार्ये कृते गाथकः इति रूपं सिद्धं भवति। नाम यः गानं करोति अथवा गाथां कथयति सः गाथकः भवति। तर्हि गानक्रिया अपि एकं शिल्पं भवति। समीचीनम्। एतद्रूपम् एवं रीत्या सिद्धं भवति। मन्ये स्पष्टं स्यात्। अग्रे गच्छामः। अस्मिन्नेव अर्थे अस्मादेव धातोः च तत्र ण्युट् इत्यपि प्रत्ययः अस्ति। प्रत्ययो भवति ण्युट् च इति। तत्र गस्थकन् इत्यतः गः इति अनुवर्तते। शिल्पिनि शुन् इत्यतः शिल्पिनि इति अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बध्यन्ते। सूत्रस्य अर्थः सरलः। गै शब्दे इति धातोः शिल्पिनि कर्तरि गम्यमाने ण्युट् इति प्रत्ययः भवति इति। तर्हि गै ण्युटः अवशिष्यते यु। ततः प्रकृते कर्त्रार्थे अस्ति वा ल्युट्? कर्तृ ल्युट् ल्युट् अपि कर्त्रार्थे अस्ति किल?
अग्रे आगमिष्यति भावादिषु अर्थेषु अपि भवति। तर्हि अत्र ण्युट् इति भवति। ण्युटः यः यु आचार्य अवशिष्टः। अत्र चकारेण किं समुच्यते? किमुच्यते? चकारः अस्ति न्युट् चकारेण किं समुच्यते? किं चका वक्तुम् इच्छति? चकारेण गः धातोः तत्र अर्थः लभ्यते खलु। गै धातुः नाम गै धातोः ण्युट् अपि भवति इति भावः। अस्तु अस्तु। पुनः थकन् अपि भविष्यति ण्युट् अपि भविष्यति। गाथकः गायनः इति समाने एव अर्थे रुक्प्रत्ययद्वयं भविष्यति। एवं खलु। तर्हि अत्र गै इति धातोः आम् तदेव आदेच उपदेशे शिति इत्यनेन आत्वं भवति। गा ण्युटः अवशिष्टः यु। गा यु एतस्य स्थाने अनादेशः। गा अन ततः आतो युक्तिन् कृतोः इत्यनेन युगागमः भवति। गाय् अन गायन ततः विभक्तिकारे कृते गायनः इति प्रयोगः सिद्धः भवति। स्त्रीत्वविवक्षायाम् अत्र उच्यते टित्वात् गायनी नाम टिदन्तलक्षणं पुरस्कृत्य नाम ण्युट् इति टित् अस्ति खलु। णिदपि अस्ति टिदपि अस्ति। णितः फलं तु आतो युक्तिन् कृतौ इत्यनेन योगागमः। टितः फलं टिड्ढाणयद्वयसजितग्नैमात्र च ठक्टैङ्कैङ्कुरपः इत्यनेन सूत्रेण ङीपः विधानम्। अतः स्त्रीत्वविवक्षायाम् अत्र गायनी इति रूपं सिद्धं भवति। गायनशब्दात् ङीप् इति प्रत्यये सति स्त्रीलिङ्गे गायनी तदेव। यः गायनं करोति सः गायन् स्त्रीलिङ्गे तु सः गायनः स्त्रीलिङ्गे तु गायनी इति। इति अस्मिन् सूत्रे भवति विशेषः। हश्च व्रीहिकालयोः इति सूत्रादारभ्य अग्रिमे पाठे पठिष्यामः मन्ये। कश्चन प्रश्नः अस्ति चेत् वदन्तु, अन्यथा मङ्गलं कुरु। नास्ति महोदय। अस्तु। ॐ विश्वनाथदेव सवितर्तुरितानि परासु वा भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यवणो विभुर्विजयते पूर्वार्थे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अधकथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शुद्धिविद्यासम्प्रदायकृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वग्रन्थप्रकरणस्य विंशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।